शिवागणोर घोरा पापकाशिनी कयानस्तमवासुन्दमया गिरिशङ्काभिजागसे यामशं गिरिशङ्कास्ते विवर्षस्तवे शिवाञ्जलित्रदां कुर्माहि पुंसे पुरुषं जगत शिवेन वदनात्वा गिरिशास्ता वदामसि यदा सर्वमिच्छादयस्मकं समानादतो अध्योदतिविद्यामतमो देवोऽसो वैकुण्ठं सर्वां करुणास्तयातधान्यः असूयस्ताम्रो अरुणोपपद्मकमन्दिरः एते मातुं रुद्राभितोदिष्यश्रवसहस्रशो वैशाखुम्हेण एमहे असव्यो वदर्पदिनेलग्रीवो विरोहितः उदैनं गोपाः दुर्शनसन्नतहारयः उदैनं विश्वभूतानि तदृष्टो प्रयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेरुषे अथो ये अस्तु तत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्चदन्वनस्तु भयोराज्ञयोच्च यास्तदे हस्तैषवपराधा भगवोप अवदत्यदनस्वगुं सहस्राक्षजयसुते विशेषशल्यानामुखाशिकोणस्वमना भव विद्यं धनुक्कवर्धनो विशल्यो भानवागमुत अनेसन्नशेषवाभुरस्सनि सङ्गजे याते हेतुर्मेढस्तमहस्ते भवोवदे धनुः तयास्मान् विश्वलक्ष्मे त्वया परिभुज नमस्ते अस्वायुधाय नमस्ते कृष्णवे उभाभ्यां गुरुवे नमो बाहुभ्यां तव धन्वने परिते धन्वने तस्मत् विश्वतः अवले विष्णुमाय अस्मिन् देहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय श्रीभवाय त्रिपुरां धराय त्रिकालाय कालाय त्रिरुद्राय त्रिगणनाय बाहवे तेनान्ये विजान्तपदे नमो नमो वृक्षेभ्यो हरिकेशेभ्यो पदे नमो नमो तत्विद्याय कृषिपदे पदे नाम पदे नमो नमो रोहितायस्तवदय वृक्षानापदय नमो नमो भद्रेवाय वृक्षानापदय नमो नमो भवन्तये वायुवस्पदाय औषधीनापदय नमो नमो उच्चैर्घोषाय कृतेते पदये नमो नमः कृष्णवेदाय धावते सत्त्वनापदये नमः नमस्तहमानाय दिव्यादिनः व्याधिनेनापदये नमो नमः ककुभाय निषङ्गिने तेनानापदये नमो नमो निषङ्गिने श्रीमते तस्करानापदये नमो नमो वञ्चते परिवञ्चते सायोनापदये नमो नमो निचेरमे परिचराय अरण्यानापदये नमो नमः शुकामिभ्यो दिगामुष्टदापदये नमो नमः श्रीमद्भ्यो नक्कन्तरुभ्यप्रमुक्तानापदये नमो नमः श्रीगिरिराय मुक्तानापदये नमो नमः विषमद्भ्यो दन्तावेभ्यश्च नमो नमः आगन्वारेभ्यः प्रतिदानेभ्यश्च नमो नमः आयतेभ्यो विषदेभ्यश्च नमो नमः दिव्यामिभ्यश्च नमो नमः आसेनेभ्यश्च यानेभ्यश्च नमो नमः सुमद्भ्यो जानेभ्यश्च नमो नमः तिष्ठभ्यो दावभ्यश्च नमो नमः सवाहरिभ्यश्च नमो नमः श्रेभ्यश्च वलिभ्यश्च नमो नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च नमो नमः गणाभ्यश्च कुमहदेभ्यश्च नमो नमः दुष्टेभ्यो दुष्टवलिभ्यश्च नमो नमः व्राजेभ्यो व्राजवलिभ्यश्च नमो नमः गणेभ्यो गणवलिभ्यश्च नमो नमः विश्वरूपेभ्यश्च नमो नमः महाभ्यश्चिल्लकेभ्यश्च नमो नमः नदिभ्यो नदेभ्यश्च नमो नमः देभ्यः अतवलिभ्यश्च नमो नमः सेनाभ्यश्च नमो नमः शत्रुभ्यश्च नमो नमः तक्षकालेभ्यश्च नमो नमः कुलालेभ्यश्च कर्मालेभ्यश्च नमो नमः बुद्धिष्टेभ्यो निशालेभ्यश्च नमो नमः सुकृभ्यो जन्मभ्यश्च नमो नमः रुद्रेभ्यश्च निभ्यश्च नमो नमः स्वभ्यश्च मदिभ्यश्च नमो नमः नमो भवाय रुद्राय नमः सर्वाय नमः नमो नीलग्रीवाय निगण्ठाय युक्तकेशाय नमः सहस्राक्षाय धन्वने नमो गिरिशाय विष्टाय नमो मेरुस्तमाय नमः नमो रस्वाय नमः भवते नमः श्रीयते नमो रुद्राय समृद्धने नमो अग्र्याय प्रथमाय नमः अद्वैताय नमः शीघ्राय नमः ऊर्ध्वाय नमः स्वन्याय नमः स्रोतस्याय दीप्ताय नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय वरदाय नमो मध्यमाय गल्भाय नमो जगन्याय नमः स्तोभ्याय प्रसर्याय नमो याम्याय क्षेम्याय नमो वर्याय खल्याय नमः स्तोकाय वसान्याय नमो वन्याय नमः श्रवाय प्रतिश्रवाय नमः आदिशेनाय दासुदाय नमः शूराय नमो विन्दते नमो वर्गिनाय नमो विन्दते नमो विन्दते नमो सुदाय
नमो दूताय च प्रेताय नमो निसंगिने च सुधिपते नमस्ते श्रेष्ठमेताय दिने नमस्वादाय कर्मणे नमस्त्याय च पत्याय च कार्याय च दूताय च रस्याय नमो नाथ्याय च वैजन्ताय च नमः कोप्याय च वट्याय च नमो वर्षाय च नमो मेघ्याय च विद्याय च नमः इंद्रियाय च सत्याय च नमो वाद्याय च रेष्ट्याय च नमो वासव्याय च वासवाय च हर हर सोमाय च रुद्राय च नमस्ताम्राय च नमो उग्राय च देवाय च नमो देवाय च देवाय च नमो नमस्काराय नमः शंभवे च मयो भवे शंकराय च महेश्वराय नमः शिवाय च शिवधराय च नमस्तेभ्याय च गौर्याय च नमः पार्याय च मार्याय च रुद्रधराय च रुद्रधराय च नमः आचार्याय च लाभ्याय च नमः सत्वाय च भेद्याय च नमः त्रिकट्याय च प्रवाच्याय च नमः हिरण्याय च प्रमथ्याय च नमः किंकुलाय च क्षेनाय च नमः कमर्दिने च नमः नस्तयाय च नमः भोजाय च रुद्राय च नमः कल्प्याय च केशाय च नमः स्वाध्याय च उपरेष्टाय च नमः गौरवदयाय च वेष्टाय च नमः पावकव्याय च रस्याय च नमः शुक्याय च आदित्याय च नमः लोक्याय च नमः ऊर्व्याय च सौम्याय च नमः पर्ण्याय च वर्णदिभ्याय च नमः बगलमानाय च विष्णवे च नमः कृते च प्रकृते च नमः वक्रेभ्यो देवानागुरुदेभ्यो नमः विष्णुदेभ्यो नमः विष्णुभक्तेभ्यो नमः नीलदेभ्यो नमः मेवद्भ्यः राभेयन्नदत्पदे दरिद्रमीललोहिता येषां वशानां येषां पशूनामाभिर्मारोमो येषां किञ्चनामुलो याते रुद्रस्य वा धनुस्य वा विश्वाः वेदते रुद्रस्य वेदते दयानो प्रतीपते इमामं रुद्राय तपदेकवर्धिने चेद्वीराय भवनामहे मतिं हिताश्रमसंयुपदे दुष्पदे विश्वं पुष्टग्रामे अस्मिन् अनादरं मृडानो रुद्रोदनो वयसु दक्षिणवीराय नमता विधेमते आरात्ये गोग्नदपूर्वजज्ञे चेद्वीराय नमस्ते अस्तु रक्षाजनोदितदेव बृहदाजन शर्मा यच्चद्विवरः सुहेतुदञ्जलसंयुवान् प्रकन्नमेव परमपुत्रम् राजरित्ररुद्रस्तवान्यन्ते स्मरणोसेन हरिणो रुद्रस्य हेतुर्णत्वरित्वेदस्य धर्मग्रन्थायोः नमस्तेनामवद्भ्यस्तरस्वमेव शोकायतनयाय प्रया मेरुष्टमशिवतमशिवोनस्तमना भव परमे उच्चाय धर्मिदाय प्रत्युपधानाचरविनाकं विप्रदाय विकिरीतविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकुमेतयोन्यमस्मन्योपन्तुदाः सहस्राणि सहस्रबाहोस्तव हेतयः दासामीशानो भगवपराजीरानुखान्तुते सहस्राणि सहस्रजोये रुद्रादिभूम्याः केशाकुं सहस्रयोजनेव जन्मानि जन्मते तस्मिन् महत्यर्नवेन्द्रक्षेपमासे नीलग्रीवादिकण्ठाः सर्वादक्षमातराः नीलग्रीवादिकण्ठादिवगुं रुद्रोपस्थिताः ये वृक्षे सुस्पिन्दरा नीलग्रीवाविलोहिताः ये भूतानामधिपतयो विशिखासक्तवर्धिनः ये अन्येषु विद्यन्ति भाग्येषु उपदोजनान् ये वदामतिरक्षैलमृदाय विदः ये कीर्तानि प्रदन्ति सुखावन्तो निशक्तिनः य एतावन्तश्च भूयासं तदुषो रुद्रावितस्तिरे येषाकुं सहस्रयोजनेव जन्मानि जन्मते नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये वर्षमिदमस्तेभ्यो दशप्राणे दशदक्षिणा दशप्रदेशे दशोदीचेदशोत्वास्तेभ्यो नमस्ते नमस्ते युष्मयस्तनोद्वेषितं भोजं वे ददामि त्रिभगं सिदामहे तदन्तिं पुष्टिवर्धनम् यो रुद्रो अग्नस्योऽप्स्यो शरीरयो रुद्रो विश्वभुवनाविवेदस्मै रुद्राय नमोऽस्तु नमस्ते सुधन्वायो विश्वसज्ञे निवेदस्य इक्ष्वाः महेशो वरदाय रुद्रं नमो विक्रमसरं तवस्य अयं मे अस्तु भगवान् अयं मे भगवत्तरः अयं मे विश्ववे तदोयं च विमर्शनः एते सहस्रमयं वासां मृत्योमर्त्याहन्तमे तान्यज्ञसमय सर्वान् वेदयामहे रुचमे स्वाहा रुचमे स्वाहा नानानां कृष्णरुद्रोमाविशान्तकः तेनान्नेनाप्यायस्व ॐ नमो भगवते रुद्राय शम्भवे मृत्युर्मे पाहि सदाशिवो अपमृत्युर्नश्यतु आयुर्वर्धता ॐ शान्ति शान्ति शान्तिः ॐ एकादमे दुःखस्तमे पञ्चदशमे सप्तदशमे नवदशमे एकादशमे त्रयोदशमे सप्तदशमे नवदशमे एकविंशतिष्टमे त्रयोविंशतिष्टमे पञ्चविंशतिष्टमे सप्तविंशतिष्टमे नवविंशतिष्टमे त्रयोदशमे चौदशमे द्वादशमे षोडशमे विंशतिष्टमे चतुर्विंशतिष्टमे त्रयोविंशतिष्टमे चतुर्विंशतिष्टमे వాటర్ వస్తుంది జస్ట్ అట్లా వస్తుంది ఓం హిరణ్యవర్ణాం
सहस्रजा चन्द्रां हिरण्मये लक्ष्मीं जातवेदो महावः कामावः जातवेदो लक्ष्मीमनमगामिने यस्यां हिरण्यं विन्देयं कामस्त्वं पुरुषानहौ अश्वपूर्वामृतमध्यामस्तिनादप्रबोधिने श्रियं देवीमुपक्वये श्रीमादेवी सदा कांसोऽस्मितां हिरण्यप्राकारामार्धाञ्जलन्ते तृप्तां दर्पयन्ते पद्मे स्थितां पद्मवर्णां तां योपक्वये श्रियं चन्द्रां प्रभासां विशताज्वलन्ते श्रियं लोके देवदशामुदारा तां पद्मने चरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतान्त्वाप्रुणे आदित्यवर्णे तपसोदि जातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य वलानि तवदानदन्तमायान्तराय सवाक्यारश्मे उपैतुमां देवसखः कीर्तिश्चमनिना सह राजर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमध्यं ददातु मे च्युत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानेन्द्र मे गृहात् ॐ गन्धद्वारां कलादर्शां नित्यपुष्टां ईश्वरेतुं सर्वभूतानां काव्योपक्वये श्रियम् ॐ लक्ष्मीर्दिव्यैर्गणेन्द्रै परिवरगतिदैः साविदाय कुम्भैः नित्यं सा पद्महस्ता ममोदुजुरे सर्वमानन्दयुक्ता लक्ष्मीं क्षीरसमुद्ररत्न्यां श्रीरङ्गरामेश्वरे आदे भूतनमस्तदेवमर्यां लोकैकदेवान्पुरा श्रीमन्मन्दकराचलद्धरो ब्रह्मेन्द्रनादराकरैर्वन्दे कमलासनस्तात् बालाककोटिप्रतिभान्तिनेत्रां भजेव अम्बां जगदीश्वरीं त्वा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते ॐ श्रीं रमराम्भा मातायै नमो नमः मल्लिकार्जुन देवताभ्यो नमः जलादिवासानन्तरे अभिषेकपूजायाम् अहं करिष्यामः एतत् पूर्वोक्तसङ्कल्पविधानेन लोककल्याणार्थं श्री भ्रमराम्बसमेत मल्लिकार्जुन स्वामी उत्सव विग्रहेण अहं तदङ्गात्वा धान्यादिवाद पूजा कार्यक्रमम् करिष्यामः ॐ एतत् सर्वापदनिवारणार्थं सर्वधान्यसमृद्ध्यार्थं श्री भ्रमराम्बसमेत मल्लिकार्जुन स्वामी उत्सव विग्रह धान्यादिवादमहं करिष्यामः बोल भ्रमराम्बसमेत मल्लिकार्जुन भगवान की जय। बोल भ्रमराम्बा माता की जय। बोल मरकतलिंगेश्वर भगवान की जय। अहं मम मल्लिकार्जुन स्वामी देवालयसन्निधौ श्री भ्रमराम्भ मल्लिकार्जुन उत्सव विग्रहायां प्राणप्रतिष्ठसमये धान्यादिवादमः करिष्यामः అందరూ అనండి మమ మమ अस्माकं धर्म अर्थ काम मोक्ष चतुर्विध फलपुरुष सिद्ध्यर्थं एतत् दिनावधि जन्म जन्मान्तरार्जित समस्त पाप क्षयार्थं फलसिद्ध्यर्थं नाम राशिवशात् जन्म राशिवशात् नाम अंशवशात् जन्म अंशवशात् जन्म लग्नवशात् गोचारवशात् अंगग्रहवशात् भावग्रहवशात् दिक्पालकवशात् ये ग्रह अरिष्ट तान स्थिताः तेषां ग्रहाणां अरिष्ट स्थान स्थिति कृत दोष निर्वारण द्वारा सर्वेषां ग्रहाणां शुभ एकादश स्थान फल व्याप्यर्थं दीर्घायु विपुल धनधान्य हिरण्य रत्नाद्य विच्छिन्न अनंत कीर्ति स्थिरलक्ष्मी लाभ शत्रु पराजय पूर्वक
తదాభిష్ట సిద్ధ్యర్థం ఏతత్ ఆలయ స్థితగర్భ గృహాంతరానిక శుకనాసిక ముఖమంటప నంది మంటప యాగమంటప గీతావాద్య మంటప చూర్ణికోత్సవ మంటప సంయోగ మంటప పరిధి రాక్షస మంటప మృగయాత్ర మంటప కౌతుక మంటప ఆస్థాన మంటప స్వస్తి మంటప సర్వతోభద్ర మంటప స్నాన మంటప స్నపన మంటప యాగ మంటప వైవాహిక మంటప వచన మంటప భోజన మంటప నీరాజన మంటప విహార మంటప శయన మంటప నృత్య మంటప జ్ఞానోపదేశ మంటప భోగ మంటప గోపుర దిక్పాలకాది సప్త ప్రాకారేషు చతుర్వాధారాదిషు తత్తత్ దేవత స్థాపన సిద్ధ్యర్థం మూర్తి విగ్రహమూర్తి ప్రాణ ప్రతిష్ఠ కళాన్యాస నేత్రోన్మీలన ధేనుపూర్వక దీపికాయుక్త మహోదన దర్శన ప్రతిష్టాంగ సమయే ప్రతిష్ఠిత దేవత పూజ సమయే అహం కలశమార్జన ఆశీర్వదనాంతం అముక దేవత ప్రతిష్టాపన మహాకర్మ కరిష్యమాన సమయేన అహం ధాన్యాదివాసం ఫలాదివాసం పుష్పాదివాసం కరిష్యామః అదో నిర్విఘ్నేన సర్వ కర్మ పరిసమాప్యం తదంగాః శయ్యాదివాసనం అహం కరిష్యామః తదంగాః కలిశారాధనం అహం కరిష్యామః. ఓం శ్రీ భ్రమరాంబ సమేత మల్లికార్జున సమేన ధాన్యాదివాసమే కలశ పూజాయాం కరిష్యే. కలిశస్య ముఖే విష్ణు కంఠే రుద్రస్తమహస్త్రిత మూలే తత్ర స్థితో బ్రహ్మ మధ్యే మహస్త్రిగణాత్మృత కుక్షౌ దశాఘరः సర్వే సప్తద్వీపావసుంధర ఋగ్వేదో యజుర్వేదో సామవేదో దర్వణ అంగైస్తదైతత్సర్వే కలిశామృతమహస్త్రిత గంగే చాయమునే చైవ కృష్ణా గోదా సరస్వతి నర్మదే సింధు కావేరీ జలేస్మిన్ సన్నిధిం కురు. ఓం आपो वा इदं सर्वं विश्वभूतान्याभः पशवापो मृदामापो साम्राडवो विलासाश्चादगुं सर्वं ज्योतिगुं सर्वं यजगुं सर्वं सर्वं समन्नः कलिशोदकेन रुद्रादिदेवतमावाख्याम् ओङ्कारबीजाक्षरमन्त्रमावाख्याम् ओङ्कारबिन्दुसंयुक्तं नित्यं जायन्ते योगिनः कामदं मोक्षदं दैवानकाराय नमो नमः. ओम अष्टोविधोपचारे कलिशोदकेर्व्याधि देवं आत्मानां च उत्सवमूर्तिं सम्प्रोक्ष पूजा द्रव्याणि सम्प्रोक्ष पीठायां सम्प्रोक्ष आत्मानां च सम्प्रोक्ष. ओम श्री भ्रमरांब समेत मल्लिकार्जुन स्वामी देवता पूजायां धान्यादिवास पूजायां कर्मणः महं करिष्यामः. बोल भ्रमरांब समेत मल्लिकार्जुन भगवान की जय. बोल भ्रमरांब समेत मल्लिकार्जुन भगवान की जय. गणानां त्वा गणपतिं भवामहे कविं कवीनामुपभद्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्राह्मणस्पदान् शृण्वन्नो दिव्यस्तेजसादनम्. ओम श्री महागणाधिपतये नमः. प्रत्यग्रारुणकान्तिकां तव कुशं प्रत्येन्द्रबिम्बाननं भद्राकारं महासुतं पशुपतिं हृत्सङ्गमध्ये स्थितं पादं मोदकमङ्कुशं भवहरं पादं दधानाम्बरं वन्दे श्रीगणनायकं शिवदूतं चन्द्रार्कमौलिं शिवं श्रीगणाधिपतये नमः. అందరూ అమ్మవారిని స్మరణ చేయండి. ఓం గౌరీ విమహ యదలిరాణి దక్షతి ఏకపదే
द्विपदे चतुष्पदे अष्टापदे नवपदे बभूवसि सहस्राक्षर परमेभ्यो मन्न गौरी देवताभ्यो नमः। ओम उमाकाप्यायनी गौरी काली हैमवतीश्वरी शिवा भवानी शर्वाणी मृडानी चंडिकांबिका आर्यादाक्षायणी चैवा मेनका यदिदात्मजा स्कंदमातया शीला भक्तरक्षा कतुंदरे। ओम श्री भ्रमरांबसमेत मल्लिकार्जुन स्वामिने नमः। गौरी देवताराधनम् अहं करिष्यामः। तदंगा भ्रमरांबा मल्लिकार्जुन स्वामी उत्सवमूर्तिं धान्यादिवादं माहं करिष्यामः। ఒక్కసారి ఆ యొక్క మల్లికార్జున స్వామిని ధ్యానం చేసుకోండి. వందే శంభుం మహాపతిం సురగురుం వందే జగత్కారణం వందే పన్నగభూషణం మృగధరం వందే పశూనాం పతిం వందే సూర్యశశాంకవక్నినయనం వందే ముకుందప్రియం వందే భక్తజనాశ్రయం తవరదం వందే శివం శంకరం शुद्धस्फटिक संकाशं शुद्धविद्यप्रदायकं शुद्धानन्दं दिदानन्दं सदा शिवमहं भजेत्। ओम श्री साम्भाय नमः। भ्रमरांबसमेत मल्लिकार्जुन स्वामिने नमः। पुष्पपूजायाम् अहं करिष्यामः। షార్టేజ్ ఉంది ఒకటి. ఓం నిధనపతే నమః నిధనపదాంతికాయ నమః ఊర్ధ్వాయ నమః ఊర్ధ్వలింగాయ నమః భవాయ నమః భవలింగాయ శర్వలింగాయ నమః శివలింగాయ నమః భవలింగాయ నమః దివ్యాయ నమః దివ్యలింగాయ నమః పరమాయ నమః పరమలింగాయ నమః ఏతత్తోమస్య సూర్యస్య सर्वलिंगं स्थापयति प्राणमन्त्रं पवित्रं तज्जोजातं प्रपद्यामि तज्जोजाताय वै नमो नमः। भवे भवे वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो कालाय नमो करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाथाय सर्वभूतदमनाय महोन्मनाय नमः। अघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवो। धान्यादिवादनमहं कृत्वा అందరూ అనండి సపత్నికో యజమాన దుగ్ధాసనే ఉపవిశ్య సపత్నికో యజమాన దుగ్ధాసనే ఉపవిశ్య ఆచమ్య ప్రాణాయామ్యః. ఒకసారి మీరు ఇద్దరు ప్రాణాయామం చేయండి. ఓం अंगुल्याः क्रीणादिकाग्ने संपीड्यं भावनाजनं प्राणायामं विधि प्रोक्ता ऋषिभिः यो देवीदविदात्माकं धियो वर्गस्य धीमहि। अक्षय कट्कोंडि। ओम देशाकालवदङ्कीर्त्य मम गृहे प्रचुरधान्य पुत्रपौत्र सुखसम्पदा सिद्ध्यर्थं धान्यादिवादनमहं करिष्ये। गोमेव परिप्ता वस्त्रादर्च्यते शुद्धभवं किञ्चित् धान्यं विगीर्य ओम ओम धान्यमदितनिहृदयान् प्राणयात्वा पाणयात्वा व्यानयात्वा दीर्घमनो प्रतिते माविषेदान् देवो वद पिता हिरण्यवाणिः प्रतिगृह्ये त्वच्चित्रेण पवित्रेण अवतो सूर्यस्य रश्मिभिः इदमन्त्रेण देवतं स्वापयित्वा देवो परिवृत्तामादात्या तस्योः परिपुनः प्रचरन् धान्यातगुणं
प्रक्षेपेत् तदा गन्धाक्षतकुशां चक्षुपेत् पश्चात् षोडशोपचारैः पूजयेत् इति धान्यादिवादामहं कृत्वा ॐ अरे मला वाटतो ఇంట్లో రాపేందతత్పదే దరిద్రం నీలలోయిలా ఏషాం याते रुद्र शिवा जन शिवा विश्वाः वेशजे शिवा रुद्रस्य वेशजे दयानौड देवसे इमागं रुद्राय नमसे कवर्धिने यद्वीराय प्रभरामहे मतिम् यथा अष्टमसत्यमदेकदशपदे विश्वं पुष्टं ग्रामे अस्मिन् अनादरम् शिवानो रुद्रोतमो मे सुरेशे यद्वीराय नमसा विधेमते आराध्य कोट्यवदभूर्जग्ने यद्वीराय नमस्मेते अस्तु रक्षादिनोदिदेवं रूप्यदाद्र शर्म यत्विवरः स्वहेतु संगतदं युवानं गन्नदेववात्ममुग्रं गुडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्यो बन्धुसेनाः परिणो रुद्रस्य हेतुर्विनक्तपरित्वेजस्य धर्मद्रहायोः अवस्थिरा भगवत् वंदे जगत्कारणं वंदे वन्नगभोजनं मृगधरं वंदे पाशूनां पदे
वंदे पशूनां पतिं वंदे सूर्यजाङ्गवक्निनयनं वंदे मुकुन्दप्रियं वंदे भक्तजनाश्रयं च वरदं वंदे शिवं शङ्करं शुद्धस्फटिकसङ्काशं शुद्धविद्युप्रदायकं शुद्धं पूर्णं तदा अनन्तं तदा शिवमहं भजेत् ॐ श्रीरामाय नमः पञ्चब्रह्ममन्त्रेण शुद्धोदकस्नानं सज्जोजातं प्रपद्यामि तज्जोजाताय वै नमो नमः भगवद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोराधरेभ्यः सर्वेभ्यो सर्वधर्मेभ्यो नमस्ते रुद्ररूपिभ्यः ईशान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे हस्ततः शिवो पञ्चब्रह्ममन्त्रेण शुद्धोदकस्नानं कमलयामि पञ्चामृतं समेत मल्लिकार्जुनस्वामिने नमः अथ पञ्चामृतस्नानं आप्यायत्वमेतुते विश्वदस्तोमवृष्टियम् अवावादिस्य वन्दते क्षीरेण स्नापयामि ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्मादिब्रह्मा शिवो मे अस्तु सदा शिवो ओम दरिद्राय विश्वस्य भार्यः द्रव्योपाकर्तनाय तन्नाश्रावयामि तदिस्नानानन्तरं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ओम श्री भ्रमरांब समेत मल्लिकार्जुनस्वामिने नमः क्षीरस्नानं समर्पयामि अधिक्रामुन्नकारिशं दस्नारश्वस्य वाजिनः सुरभिनो काकरत्वनायोगं विदारित अधुना स्नापयामि तदस्नानानन्तरम् ओम श्री भ्रमरांबा माताये नमो नमः दधिस्नानं समर्पयामि ओम श्री अघोरेभ्यो घोरेभ्यो घोरघोराधरेभ्यः सर्वेभ्यो सर्वधर्मेभ्यो नमस्ते रुद्ररूपेभ्यः श्री भ्रमरांब समेत मल्लिकार्जुनस्वामिने नमः ओम ज्योतिरसिते ज्योति अघोरेभ्यो घोरेभ्यो घोरघोराधरेभ्यः सर्वेभ्यो सर्वधर्मेभ्यो नमस्ते गुरुरूपेभ्यः स्थापयामि नमः शम्भवे यजमयोपवे च नमः शङ्कराय नमः शिवाय च शिवधराय च श्रीभ्रमरांबा मातायै नमो नमः घृतस्नानं समर्पयामि ॐ श्रीभ्रमरांबादेव्यै नमो नमः आद्येन समर्पयामि मधु आदारुदाय दे मनुष्यरं गोविन्दरा आन्ते Thank you.
वरस्तु नग्विदातु मानो वनस्पतिर्मधुमागुमस्तु सूर्यः आर्तिर्गावो भवन्तु नः स्नापयामि मधुस्नानानन्तरम् वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो करविकरणाय नमो मनाय नमो कलप्रमगणाय नमः सर्वभूतनमनाय नमो मनोन्मनाय नमः ओम स्वादोमस्य दिव्याय स्वादुरिन्द्राय सुमवीवनाम्ने स्वादुर्मित्राय वर्णाय वायवे बृहस्पतये मधुमामनाभ्यः श्रीगणया स्थापयामि श्रीगणस्नानानन्तरम् सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्त्वमे भवोद्भवाय नमः भ्रमराम्बा समेत मल्लिकार्जुन स्वामिने नमः शरदर स्नानं समर्पयामि अदा फालोदक स्नानं बलाय पुष्पाय भ्रमराम्बदमेत मल्लिकार्जुन भगवान् की जय। ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्योदोत्रिहवे नमः नमस्ते अस्तु तन्मने बाहुभ्यां उदते नमः यादये शिवतमादिवं भगवते धनुः शिवादरव्याय तपसयानो रुद्रमुनया जाते रुद्रशिवादनो रघोरा पापकाशिनी दयास्तनुवाजं तमया गिरिचन्द्रा विजाकते यामिदं गिरिचन्द्रहस्ते विपर्शस्तवे शिवां गिरित्रतां कुर्वन्ति शिवेन वदता गिरिजास्तावदामति यदा न सर्वमिच्छगमयात्महुं सुमनाहसतु अध्यवोचदति पितार्यलोकैक्योऽभिषक् नमोऽस्तु नीलग्रीवाय सहस्राक्षाय पीडुले अतो ये अस्त्रप्राणो हस्तेभ्यो नमः समुञ्चदन्मनस्मोऽयोनात्तियोद्राम् यास्तते हस्तैलोपनमोपनम् सहस्राक्षाय पीडुले नित्यदिव्यानां दाशिवनास्मनाभव नित्यं कलौकवर्तिनो विशल्यो बाणवारुमुदा याते दुर्मेष्महस्ते नमो मदेनो अयास्माद्विश्वस्य नमस्ते अस्मदाय ईश्वरे उभाभ्यां नमे नमो बाहुभ्यां तपन्मे अतो ये विष्णवारे अस्मन्निदेयम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय ब्रह्मगाय त्रिपुरान्तकाय विभूतिकालाय कालाय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः हर हर नमः सोमाय रुद्राय नमस्काराय दारुणाय अस्मिन् महत्जन्मे
नीलायेन्दरिक्षे भवादे नीलग्रीवा श्रीकण्ठाचलबाला क्षमाचला नीलग्रीवा श्रीकण्ठादिवसंवृद्धा उपश्रिता ये वृक्षे नीलग्रीवा विलोहिता ये भूतानामधिपतयो विलीनासागवर्तिना ये अन्येषु विविधेषु विलोहिताः ये पदाम्पति रक्षयायप्रदायुभिलः ये दीर्घानि प्रचरन्ति सुरावन्तो निषङ्गिणः य एतावन्तस्य भूयागुंसस्य दिजोरुद्रावितस्तिरे तेषां सहस्रयोजनेव तन्वानि तन्मते नमो रुद्रेभ्यो ये भूभ्यां ये अन्तरिक्षे ये दिवे सामन्नं पादो नमस्तेभ्यो दशप्रादे दशदक्षिणा दशप्रदेशे दशोरेजे दशोद्वास्तेभ्यो नमस्ते नो मृडयन्दुदे यं विष्णो यस्तमद्वेषितं भोजं भेददामे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेवन्दनार्थं ज्योतिर्मुच्येयमामृतात् ज्योतिषो अग्नव्योऽप्सियोषधीषयो रुद्रो विश्वात्मना विवेशतस्मै रुद्राय नमोऽस्तु एते सहस्रमयजं भाषा मृत्योमर्त्याय हन्तवे तान् यज्ञश्रमाय या सर्वान् वेदामहे रुद्रवे स्वाहा ओम नमो भगवते रुद्राय संभवे सदा शिवो अपमृत्युर्नश्यतो आयुर्वर्धताम् ओम शांति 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 ओम श्री गौरांगुरुने नमः ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां हिरण्मये लक्ष्मीं जातवेदो महावः जातवेदो लक्ष्मीर्मणपगामिने यस्यां हिरण्यं विन्देयं रामश्वं पुरुषाणो अश्वपूर्वागतमध्यामस्तिनादप्रबोधिने श्रियं देवेमुपह्वये श्रीर्मा देवीर्तिसदा तांसोऽस्मितां हिरण्यप्राकारां महत्रां ज्वलन्ते तृप्तां दर्पयन्ते स्वप्ने स्थितां पद्मवर्णां तां भोगत्वये श्रियो चन्द्राग्रभासां दिशसां ज्वलन्ते श्रियं लोके देवजष्टामुदारा तां भक्तिने मेचरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो दिजातो वनस्पतिस्तव वृक्षोत बिल्वः हिरण्यं प्रभोयं गावोदास्यास्वाहाविन्देयं पुरुषाननं यस्सुप्रयतो भूत्वाजोयाय नमस्वरं श्रियं वन्दनदशन्ता श्रीकामं वदं जपेत् आनन्दकर्तमश्चैवातिक्लीलाय विश्वदा रुदासिते त्रया पुरा स्वयं वेदे विदेवता पद्मासने पद्मभूरो पद्माक्षे पद्मकं भवेत् अश्वदाय गोदाये धनदाये महाधने धनं ये द्रवां देवी सर्वकामार्थविद्धये पुत्रपौत्रधनं धान्यं मत्स्य स्वादिनवरतं प्रजानां भवति माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीशानां सूर्याभां श्रियमीश्वरी चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्योधनं मधुः धनमिन्द्रो वैनदेयं सोमं पिबतु पृथः सोमं धनस्य मर्जिनो
उदरतमहं श्रियं मनो शुभामते अहं दुर्गुण्यां प्रेदोक्तं जगत्सदा वर्गं सुतये विभावयो प्रत्यविद्युता रोहं सर्ववेदान्यब्रह्मत्विदो रोदे पद्मप्रिये पद्महस्ते पद्मालये पद्मदायाक्षे विश्वप्रिये विष्णुमनोनुकूले पद्मं हैरण्यदस्ता व्यासा पद्मासनस्था विपुलकटिकटे पद्मपत्रायदाक्षे गम्भीरानन्दनामस्तनभरणमिति शुभ्रभक्तोत्तरीया तस्मै दिव्ये नित्यां नवत्नहस्तमवगतुप्रेत सर्वमाङ्गल्ययुक्ताम् क्षीरसमुद्रादिदयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तनिर्मलां कैवल्यकाङ्कुराम् श्रीमन्मन्दगणाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधराम् त्रयोक्तिकुटुम्बिनीं गतयां वन्दे मुकुन्दप्रियाम् लक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मी प्रसन्ना मम सर्वदा वराङ्कुशोपासमभेदिमुद्रां गदैर्वहन्ते कमलादनाभ्याम् बालाकोटिप्रतिवहन्त्रिनेत्रां हृदयभवाभ्यां जगदीश्वरी माताम् स्वामिने नमः चन्दन स्नानं ॐ
కదా యూట్యూబ్ ఛానల్ కోసం కంటిన్యూ కదా అది సెల్ఫీ పెట్టిన మధ్యలో నొక్కి రైట్ कर्पूर मंगल हारति श्रीकंठय सजिति अस्तादिनादार वदन सार्वजैकरा जमकं मुचे नर्मदतुलसे जमकं मुपेर जनकमाणि अमृतंजुनं रतिरमल्लिका धुमैर गन्धधुममुरति कंबुदोलबिल्वपूगन्तुगन्तुगं रामणि कुटातिबिम्बदुगुणझरारा गुरुरिवादधीमहि गोपतिध्वजा पूर्णमङ्गलारति श्रीकण्ठय सतिः రమేష్ గారు ఆగిపోయింది ఓం శ్రీ భ్రమరాంబరమేత మల్లికార్జున స్వామినా రండి పట్టుకో చూస్తాను ఇలా పట్టుకోండి గట్టిగా ముందరికి రావాలి ఇట్లా రావాలి ఇగో ఇట్లా రావాలా ఎందుకెళ్ళి చేయాలి ఎందుకెళ్ళి చేయాలి
వెనకాల వెనకాల కిశోరచంద్రశేఖరే రజి ప్రదక్షిణం నమః. ఓం నమః శివాయ. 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 అలా కొద్దిగా సైడ్ ఇవ్వరా ఓం